मनसः काममाकोतिं वाचः सत्यमशेमहे पशूनां रूपमन्नस्य महिश्री श्रेयदाङ्गिषः कर्दमेन प्रजा भूता महि सम्भव कर्दमा सृजं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चक्ले तव समे गृहे रजदेवीं मातरं श्रियं वासय मे कुले आर्द्रायः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं यादवेदो महावः आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं यादवेदो महावः तां महावः यादवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रभोदङ्गावो दास्योऽश्वान् विधेयं पुरुषाणहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् गोविन्द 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 सोमको राजानमसृजता सन्तयोगेदान्वसृज्यन्ता तान् हस्ते कुरुता अधः शीता सावित्रे श्रीदेव्यै नमः माङ्गल्यसूत्रधारणं करोमि गोविन्द सुमोह